अथ श्रीमहाभारते विराटपर्वणि वैवाहिकपर्वणि पञ्चषष्ठितमोऽध्यायः। वैशम्पायन उवाच, ततस्तृतीये दिवसे भ्रातरः पञ्च पाण्डवाः स्नाताः शुक्लाम्बरधरा समये चरितव्रता। युधिष्ठिरं पुरस्कृत्य सर्वाभरणभूषिता अभिपद्मा यथा नागा व्राजमानमहारथा। विराटस्य सभां गत्वा भूमिपालसनेष्वथ निषेदुःपावकप्रख्या सर्वे धिष्णयेष्विवाग्नयः। तेषु तत्रोपविष्टेषु विराटः पृथिवीपतिः आजगामसभां कर्तुं राजकार्याणि सर्वशः। श्रीमतः पाण्डवान् दृष्ट्वा ज्वलतः पावकानि व अथ मत्स्योऽब्रवीत् कङ्कन् देवरूपमवस्थितं मरुद्गणैरूपासीनं त्रिदशानामिवेश्वरम्। सकिलाक्षातिवापस्त्वं सभास्तारो मया कृतः। अथ राजासने कस्माद् उपविष्टोऽस्यलङ्कृतः। परिहास्येप्सया वाक्यं विराटस्य निशम्य तत् स्मयमानोऽर्जुनो राजन्निदं वचनमब्रवीत्। इन्द्रस्थाप्यासनं राजन् नयमारोढुमर्हति। ब्रह्मण्यं श्रुतवास्त्यागी यक्षशीलो दृढव्रतः। अयं कुरूणां वृषभः कुन्तीपुत्रो युधिष्ठिरः। अस्य कीर्तिः स्थिता लोके सूर्यस्येवोद्यतः प्रभा। संसरन्ति दिशः सर्वा यशसोऽस्य गभस्तयः। उदितस्त्येव सूर्यस्य तेजसोऽनुगभस्तयः। एनं दशसहस्राणि कुञ्जराणान्तरस्विनाम् अन्वयुः पृष्ठतो राजन् यावदध्यावसत्कुरून्। त्रिंशदेनं सहस्राणि रथः काञ्चनमालिनः सदश्वैरुपसम्पन्नाः पृष्ठतोऽनुययुः सदा। अनमष्टशताः सूताः सुमृष्टमणिकुण्डलाः। अस्तु वन्मागधैः सार्धं पुरा शक्रमिवर्षयः। एनं नित्यमुपासन्त कुरवः किङ्करा यथा। सर्वे च राजानो धनेश्वरमिवामराः। एष सर्वान् महीपालान् करमाहारयत्तदा। वैश्यानिव महाराज विवशान् स्ववशानपि। अष्टाशीतिसहस्राणि स्नातकानां महात्मनाम् उपजीवन्ति राजानम् एनं सुचरितव्रतम्। एष वृद्धाननाथांश्च व्यङ्गान् पङ्गुंश्च मानवान् पुत्रवत्पालयामास प्रजाधर्मेण चाभिभो। एष धर्मे दमे चैव क्रोधे चापि यत्तव्रतः।
महाप्रसादो ब्रह्मण्यः सत्यवादी च पार्थिवः श्रीप्रतापेन चैतस्य तप्यते स सुयोधनः सगणः सहकर्णेन सौबलेनापि वा विभुः न शक्यन्ते यस्य गुणाः प्रसङ्ख्यातु नरेश्वर एष धर्मपरो नित्यम् आनृशंस्यश्च पाण्डवः एवं युक्तो महाराजः पाण्डवः पार्थिवर्षभः कथन्नार्हति राजार्हम् आसनं पृथिवीपतिः इति श्रीमहाभारते विराटपर्वणि वैवाहिकपर्वणि पञ्चषष्ठितमोऽध्यायः।